यसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुशकुं रवध्वम्मा अभिगोत्राणि सहसा गाहमानो दयो वीरा शतमन्युरिन्द्रः दृश्यवनः कृतनाकाढयो स्मारगुं सेना अवतु प्रयत्सु इन्द्र आसान्नेता बृहस्पति दक्षिणायभ्यः पुरयेतु सोमः देवसेनानामभिवन्द्यतीनां जयन्तीनां मरुतो यन्तग्रह्म इन्द्रस्य विष्णोः वरुणस्य राज्ञा आदित्यानां मरुता पुंसर्वपुग्रह्म महामनसा भुवनस्य वानां भोगो देवानां जयतामुदस्तात् उद्धरिकयमगवन्नायस्वरा मामगानां मनागुंसि उद्वृत्रहन्वाजिनां गायिनां निद्रधानां जयतां जन्तु गोखाः अस्माकमिन्द्रः समृते कुत्वरे अस्माकं जायिकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्माकु देवा अवतारेव अमेधाञ्चितं प्रतिलोभयन्ति ग्रहाणां कान्यपे परे अविवेहितः सुरैरन्धेनामिद्रास्तमसा सजन्ताम अवशिष्टा परापतसरम्ये ब्रह्मसकुंसिते गच्छामि तान्यकविश्वमामिकान् पञ्चलोक्षिकः प्रेता जयता नरेन्द्रो वः सर्वरक्षतु गावः सन्तु बाहवो नादिव्याजता सदम् असौ यासेना मरुतः परेणामव्ययिनोजसा सन्तमाना ताङ्गो हत तमसा पभ्रते नयतामि अन्यो अन्यन्न जानन्न यतवाणाः सम्वदन्ति कुमारं विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मरक्षतु स्वाहा शर्मरक्षतु मर्माणि ते वर्मणा साधयामि सोमस्त्वाराय मृतेनानुवस्ताम पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्वानुदेवा मदन्तु हरिः ओम विभ्राट्रियदेवतु सौम्यं मध्वायुतगतज्ञकथा वायुतं मा वातयुतोर्यो अभिरक्षतिर्मना प्रजाः उपभोगगुरुदा विराजति मूर्ध्यञ्जातवेदसं देवं वहन्ति केतवः दशे विश्वाय सूर्यं धेना पावकचक्षसा भुरण्यन्तञ्जना अनुत्वं वरुणपश्यसि दैव्यावद्वयो आगतकुं रथेन सूर्यत्वचा मध्वादिककुं समन्याते तं प्रज्ञतायं येन शिश्रं देवानां तं प्रज्ञता पूर्वता विश्वते मता ज्येष्ठदातिर्मरहितरघुं सर्विदं प्रतीचीनं व्रजनन्दो हसेतु निवासुञ्जयन्तमनुया सुवर्धसे अयं श्रेणश्चोदयत्स्मिगर्भा ज्योतिर्जरायुरजसोऽभिमाने इममपाकुं सङ्गमे सूर्यस्य शिशुन्नमतिवीर्यन्ति चित्रं देवानामुदगादनीकं चक्षुरुद्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्यात्मा जगदसतुगश्च आनन्दिका विविधेषु विश्वानरः सविता देवहेतो अपि यथा युवानो सदानो विश्वं जगदभिविद्वे मनीता
मानोपदेहि पितरं मोदमातरं मानः प्रियास्तन्वो हृदयैः मानसोपेतनये मान आयुगिमानो बहुमानो श्रीपुरीरिकः मानो वीरानुद्रवाणिनो बलीर्यविमता सर्वगुहाहवामहे नमो हिरण्यवाहवे श्रीनान्येति साञ्जपतये नमो नमो ऋषेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सपिञ्जराय धीमदेवतीनां पतये नमो नमो हरिकेशायोपवीतिने वृषाणां पतये नमो नमो बलुषाय व्याधिने नानां पतये नमो नमो भवस्यैत्यै जगतां पतये नमो नमो रुद्राय दशायने क्षेत्राणां पतये नमो नमः सूताय हन्त्रैवनानां पतये नमो नमो रोहिताय स्वपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवसताय गदीनां पतये नमो नमो मन्त्रिणे वायुराय क्षाणां पतये नमो नमो जयोगाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तयाधाय पतये नमो नमः सहमानाय व्याधिनां पतये नमो नमो निखङ्गिणे ककुभाय सेनानां पतये नमो नमो निषेधाय परिचराय अरण्यानां पतये नमो नमो पञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणै मुनिमते प्रसराणां पतये नमो नमः श्रितायुर्यो जगागुंसजो मुषदां पतये नमो नमो शिवभ्यो नटञ्चभ्यो विक्रन्तानां पतये नमः नमः श्रीगिरे गिरिचराय कुरुञ्चानां पतये नमो नमः युगभ्यो धन्वाय विशवो नमो नमः आतन्वायेभ्यः प्रतिददानेभ्यशवो नमो नमः आयुष्भ्यो शतशवो नमो नमो विशुद्धभ्यो विजितशवो नमो नमः स्वभ्यो जागृतशवो नमो नमः शयानेभ्यः आसीनेभ्यशवो नमो नमः शिशभ्यो भागरशवो नमो नमः स्वाभ्यः समापतिर्शवो नमो नमो श्रेभ्यो स्वपतिर्शवो नमो नमः आभ्यादिनेभ्यो विर्यन्तेभ्यशवो नमो नमः उग्राविष्णुभ्यशवो नमो नमो गणेभ्यो गणपतिर्शवो नमो नमो व्रातेभ्यो व्रातपतिर्शवो नमो नमो वृषेभ्यो वृषपतिर्शवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यशवो नमो नमः सेनाभ्यः सेनानिभ्यशवो नमो नमो रथयो रथेभ्यशवो नमो नमः श्रियासनिभ्यशवो नमो नमो भार्यो अगदेभ्यशवो नमः नमस्तक्षो रथकारेभ्यशवो नमो नमः कुलालेभ्यः कर्मारेभ्यशवो नमो नमो निकारेभ्यः कुञ्चितेभ्यशवो नमो नमः हरिभ्यशवो नमो नमः सूर्यः स्वपतिभ्यशवो नमो नमो भवाय चन्द्राय नमः सर्वाय च वसुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपटिने च विपदेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च श्रीकृष्णाय च नमो मेघस्तमाय च कुमते च नमो स्वाय च वामनाय च नमो बृहते च वैरिणे च नमो पूर्णकाय च सर्वे च नमो ज्ञाय च प्रथमाय च नमः आसवे च आदिराय च नमः शीघ्राय च सिद्ध्याय च नमः पूर्णाय च संज्ञाय च नमो नादेयाय च दिव्याय च नमो निष्ठाय च नष्टाय च नमः पूर्णजाय च गजराय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च उदराय च नमः शोभ्याय च प्रतिष्ठाय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च प्रसन्नाय च नमः पूर्णाय च कल्याय च नमो वन्याय च रक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः सुखेडाय च सुविधाय च नमः सूराय च पवने च नमो हिरण्ये च कवचे च नमो गर्भिणे च मरुदिने च नमः
आद्याय च यज्ञाय च नमो वास्तव्याय च वासुदेवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शंभवे च वसुपतये च नमः उग्राय च भीमाय च नमो देवराय च भूदेवराय च नमो हन्त्रे च हरिकेशेभ्यो नमस्काराय नमः संभवाय च मयोभवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः वाद्याय च वाद्याय च नमः प्रधनाय चोत्तरणाय च नमः शिव्याय च कुल्याय च नमः शिव्याय च प्रेण्याय च नमः शिव्याय च वाद्याय च नमः त्रिपुंशिलाय च